संस्कृत भाषा शिक्षण में आपका स्वागत है। पूर्व पाठ में हमने चेत नोचेत इन अवयवों के बारे में जानकारी प्राप्त किया। इस पाठ में हम उनकी पुनरावृत्ति करेंगे। नमो नमः। नमो नमः। संस्कृत भाषा शिक्षणे सर्वेषां स्वागतम्। पूर्वतन पाठे वयम् चेत नोचेत इति विषयं ज्ञातवन्तः। इदानीं तस्मिन्नेव विषये किञ्चिदिव अभ्यासं कुर्मः। अहं शब्दद्वयं वदामि, भवन्तः चेत् योजयित्वा वदन्तु। यथा अहं पिपासा जलम् इति वदामि, भवन्तः पिपासा अस्ति चेत् जलं पिबामि इति वदन्तु। वदन्ति वा? पिपासा जलम्। उत्तमम्। बुभुक्षा भोजनम्। धनं दानम्। विद्युत् दूरदर्शनम्। उपनेत्रं पठनम्। जलं वस्त्रप्रक्षालनम्। जलमस्ति चेत् वस्त्रं प्रक्षालयामि। पुनः वदतु। वृष्टिः छत्रम्। निर्वाचनं मतदानम्। इदानीं भवन्तः वाक्यानि वदन्ति वा? भवती वदतु। भवान् आगच्छति चेत् अहं मधुरं ददामि। अवश्यम् आगच्छामि। भवती वदतु। व्रतम् अस्ति चेत् फलं खादामि। फलं खादामि। फलं खादामि। पुनः वदतु। व्रतम् अस्ति चेत् फलं खादामि। उत्तमम्। दुग्धम् अस्ति चेत् चायं करोमि। सङ्गीतसभा अस्ति चेत् अहं गच्छामि। उत्तमम्। धनम् अस्ति चेत् अहम् आभरणं क्रीणामि। जन्मदिनम् अस्ति चेत् वस्त्राणि धारयामि। वस्त्रं धरामि। पुनः वदतु। ग्रन्थालयः अस्ति चेत् ग्रन्थं पठामि। दन्तः अस्ति चेत् दन्तधावनं करोमि। अस्ति वा दन्तः? क्रीडाङ्गणम् अस्ति चेत् क्रीडामि। धनम् अस्ति चेत् महापेटिकाम् आनयामि। धनम् अस्ति चेत् विदेशं गच्छामि। घटः अस्ति चेत् जलम् आनयामि। सम्यक्। संस्कृतम् अस्ति चेत् संस्कृतिः भवति। उत्तमम्। यानम् अस्ति चेत् ग्रामं गच्छामि। नदी अस्ति चेत् तरणं करोमि। उत्तमम्। लेखनी अस्ति चेत् लिखामि। धान्यम् अस्ति चेत् पाकं करोमि। उत्तमम्। चेत् नो चेत् वदतु। चेत् नो चेत्। अहं पुनः वाक्यद्वयं वदामि, नो चेत् इति योजयित्वा वदन्तु। भवान् शीघ्रं गच्छतु, पिता तर्जयति। भवान् शीघ्रं गच्छतु, नो चेत् पिता तर्जयति। औषधं स्वीकरोतु, ज्वरः वर्धते। औषधं स्वीकरोतु, नो चेत् ज्वरः वर्धते। सम्यक् पठतु, उत्तीर्णः न भवति। सम्यक् पठतु, नो चेत् उत्तीर्णः न भवति। पाठनार्थं सुरेशः आगच्छति, माम् आह्वयतु। पाठनार्थं सुरेशः आगच्छति, नो चेत् माम् आह्वयतु। वृक्षारोपणं करोतु, वृष्टिः न भवति। वृक्षारोपणं करोतु, नो चेत् वृष्टिः न भवति। वृथा व्ययं न करोतु, कष्टं भविष्यति। वृथा व्ययं न करोतु, नो चेत् कष्टं भविष्यति। अध्ययनं करोतु, मूर्खः भवति। अध्ययनं करोतु, नो चेत् मूर्खः भवति।
चेत नो चेत चेत नो चेत श्रीमन मम रामायण पुस्तकम आवश्यकम कृपया ददाति वा एतत् मम स्वकीयं पुस्तकम अद्य एकवारमेव ददामि एकवारं ददामि पुनः न ददामि स्वीकरोतु धन्यवादः स्वागतम् एकवारम् अहं द्विवारं शब्दं कृतवान् अहं द्विवारं दन्तधावनं करोमि अहं द्विवारं दन्तधावनं करोमि अहं दिने त्रिवारं आहारं स्वीकरोमि वारम् अहं वदामि भवन्तः वदन्तु एकवारं एकवारं द्विवारं द्विवारं त्रिवारं त्रिवारं चतुर्वारं चतुर्वारं पञ्चवारं पञ्चवारं षड्वारं षड्वारं सप्तवारं सप्तवारं अष्टवारं अष्टवारं नववारं नववारं दशवारं दशवारं अहं एकं वदामि भवन्तः वारं योजयित्वा वदन्ति वा एकं एकवारं द्वे द्विवारं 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 त्रीणि त्रिवारं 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 चत्वारि चतुर्वारं किं चतुर्वारं पञ्च पञ्चवारं षड् षड्वारं सप्त सप्तवारं अष्ट अष्टवारं नव नववारं दश दशवारं वारं वारं इदानीम् एकं नूतनम् अभ्यासं कुर्मः अहं कः किं कृतवान् इति वाक्यं वदामि वाक्यस्य अनन्तरं संख्यामपि वदामि भवन्तः वारं इति योजयित्वा वाक्यं सम्यक् कुर्वन्तु कुर्वन्ति वा उदाहरणार्थं बालकः शालां गच्छति एकं बालकः एकवारं शालां गच्छति वदतु बालकः एकवारं शालां गच्छति सः भोजनं करोति एकं सः एकवारं भोजनं करोति अहं चायं पिबामि द्वे अहं द्विवारं चायं पिबामि माता पाकं करोति त्रीणि माता त्रिवारं पाकं करोति गणेशः काशीं गतवान् द्वे गणेशः द्विवारं काशीं गतवान् अध्यापकः पाठितवान् दश अध्यापकः दशवारं पाठितवान् श्रीकृष्णः शिशुपालस्य अपराधं सोढवान् शतम् श्रीकृष्णः शतवारं शिशुपालस्य अपराधं सोढवान् सप्ताहे तैलस्नानं उत्तमम् एकम् सप्ताहे एकवारं तैलस्नानं उत्तमम् अहम् एकां विनोदकणिकां वदामि एकः विद्यालयः विद्यालये एकः छात्रः उक्तवान् अस्माकम् अध्यापकस्य वर्षे द्विवारमेव कोपः आगच्छति इति अन्यः छात्रः उक्तवान् एवं वा आम् प्रथमः उक्तवान् एकवारं कोपः आगच्छति चेत् षण्मासपर्यन्तं तिष्ठति इति उक्तवान् अस्तु इदानीम् अहम् उत्तरं वदामि उत्तरस्य प्रश्नं पृच्छन्ति वा त्रयोदशवारं सूर्यनमस्कारं करोति अहं सप्ताहे त्रिवारं मन्दिरं गच्छामि भवान्
सप्ताहे कतिवारं मन्दिरं गच्छति? भवान् सप्ताहे कतिवारं मन्दिरं गच्छति? सज्जनाः एकवारमेव वदन्ति। सज्जनाः कतिवारं वदन्ति? सम्भाषणसन्देशः मासे एकवारं प्रकाशितः भवति। सम्भाषणसन्देशः मासे कतिवारं प्रकाशितः भवति? माता दशवारं पठतु इति वदति। माता कतिवारं पठतु इति वदति? दिने द्विवारं वार्तां शृणोमि। दिने कतिवारं वार्तां शृणोमि? बाबर बहुवारं भारतस्य उपरि आक्रमणं कृतवान्। बाबर कतिवारं भारतस्य उपरि आक्रमणं कृतवान्? अहं द्विवारं स्नानं करोमि। भवान् कतिवारं स्नानं करोति? इदानीं किञ्चित् अभ्यासं कृतवन्तः, भवन्तः वाक्यं वदन्ति वा? भवती वदतु। अहं दिने एकवारं अलङ्कारं करोमि। उत्तमम्। अहं वर्षे द्विवारं प्रवासं गच्छामि। उत्तमम्। अहं वर्षे द्विवारं दन्तवैद्यसमीपं गच्छामि। सम्यक्। दिने एकवारं मन्दिरं गच्छामि। अहं दिने एकवारं महाविद्यालयं गच्छामि। अहं दिने एकवारं चलनचित्रं पश्यामि। अहं दिने एकवारं अध्ययनं करोमि। अध्ययनं करोमि? अहं दिने एकवारं अध्ययनं करोमि। अहं सप्ताहे एकवारं दन्तधावनं करोमि। महापुरुषः। अहं दिने त्रिवारं विपणिं गच्छामि। अहं दिने त्रिवारं सन्ध्यां करोमि। उत्तमम्। अहं दिने त्रिवारं पितरौ नमामि। अध्यापकः मां दिने दशवारं भर्सयति। तर्जयति। पुनः वदतु। अध्यापकः मां दिने दशवारं तर्जयति। अहं दिने द्विवारं स्नानं करोमि। अहं सप्ताहे एकवारं सुन्दरकाण्डं पठामि। अहं दिने गोसेवां करोमि। कतिवारं गोसेवां करोति? द्विवारं गोसेवां। पुनः वदतु। अहं दिने द्विवारं गोसेवां करोमि। उत्तमम्। अहं दिने एकवारं क्रीडामि। उत्तमम्। अब आप जान गए होंगे कि एक बार, दो बार, तीन बार इत्यादि अर्थ में एकवारं, द्विवारं, त्रिवारं इनका प्रयोग किया जाता है। प्रश्न करते समय कतिवारं इस प्रकार इसका प्रयोग होता है। वयं इदानीं एकैकं शब्दं योजयित्वा दीर्घं वाक्यं रचयितुं शक्नुमः। तादृशं एकम् अभ्यासं वयं इदानीं कुर्मः। अहम् एकं शब्दं वदामि, अन्य एकं शब्दं योजयन्ति वा? खादितवान्। कः खादितवान्? रामः खादितवान्। उत्तमम्। कुम्भकर्णः खादितवान्। उत्तमम्। प्रशान्तः खादितवान्। कः खादितवान्? घटोत्कचः खादितवान्। उत्तमम्। भीमः खादितवान्। भीमः खादितवान्। खादितवान्। कः खादितवान्? रामः खादितवान्। रामः किं खादितवान्? रामः फलानि खादितवान्। रामः फलानि खादितवान्। रामः किं खादितवान्? रामः ताम्बूलं खादितवान्। रामः ताम्बूलं खादितवान्। रामः फलं खादितवान्। रामः किं खादितवान्? रामः फलं खादितवान्। इदानीम् एतानि त्रीणि पदानि न परिवर्तनीयानि, अन्यदेकं पदं योजयतु। रामः ह्यः फलं खादितवान्। उत्तमम्। रामः ह्यः फलं खादितवान्। अनन्तरं रामः ह्यः हस्तेन फलं खादितवान्। उत्तमम्। रामः ह्यः हस्तेन
फलं खादितवान्। अन्यत् पदम्। रामः ह्यः हस्तेन गृहे फलं खादितवान्। उत्तमम्। रामः ह्यः हस्तेन गृहे फलं खादितवान्। अनन्तरम्। रामः ह्यः हस्तेन पठनानन्तरं फलं खादितवान्। उत्तमम्। रामः ह्यः हस्तेन पठनानन्तरं गृहे फलं खादितवान्। एवं दीर्घं वाक्यं रचयितुं वयं शक्नुमः। वयम् इदानीम् एकं सुभाषितं शृणुमः। आत्मार्थं जीवनोकेऽस्मिन् को न जीवति मानवः, परं परोपकारार्थं यो जीवति स जीवति। आत्मार्थं जीवलोकेऽस्मिन् को न जीवति मानवः, परं परोपकारार्थं यो जीवति स जीवति। यो जीवति स जीवति स जीवति। सुभाषितस्य अर्थः एवमस्ति, स्वस्य निमित्तं सर्वे मानवाः जीवन्ति, तत्र आश्चर्यं किमपि नास्ति, किन्तु यः अन्येषाम् उपकाराय, सेवायै, सन्तोषाय, हिताय जीवति सः एव वास्तविकतया जीवति, तस्य जीवनमेव धन्यम् इति। सुभाषित का अर्थ ये है, इस संसार में स्वयं के लिए अर्थात अपने सुख के लिए प्रत्येक मनुष्य जीता है, परंतु दूसरों के लिए ही जो इस संसार में जीता है वही महात्मा है, उसी का जीवन सार्थक है। वयम् इदानीम् एकं दृश्यं पश्यामः, यत्र वारम् इत्यस्य बहुवारं प्रयोगः भवति। आइए अब हम आपको एक दृश्य दिखाते हैं जिसके संभाषण में वारम का प्रयोग बार बार किया गया है। रंजनी, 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 कति वारं आह्वयामि? किम् अम्बा? गृहपाठः अस्ति खलु, पुस्तकम् उद्घाटयतु। एतं पाठं एकवारं पठतु। अद्य गणितपाठः द्विवारं लेखनीयः अस्ति, अहं गणितसूत्रं न स्मरामि एव। तत्र किमस्ति, दशवारं तदेव पठतु, तदा स्मर्तुं शक्नोति। अस्तु। कति वारं आह्वयामि? एतं पाठं एकवारं पठतु। दशवारं तदेव पठतु। अद्य गणितपाठः द्विवारं लेखनीयः अस्ति, अहं गणितसूत्रं न स्मरामि एव। किं च करोति सः, किं च करोति, किं च करोति सः, किं च करोति? एकवारं उत्पतति, द्विवारं उत्पतति, त्रिवारं उत्पतति, पुनः पुनः उत्पतति। एकवारं उत्पतति, द्विवारं उत्पतति, त्रिवारं उत्पतति, पुनः पुनः उत्पतति। स्वेदः जायते, श्रमः जायते, तस्य स्वेदः जायते, श्रमः जायते। किं कथयति
सः किं कथयति एकवारम् उत्पतति द्विवारम् उत्पतति त्रिवारम् उत्पतति पुनः पुनः उत्पतति अब आप जान गए होंगे कि एक बार दो बार तीन बार इत्यादि अर्थ में एकवारम द्विवारम त्रिवारम इनका प्रयोग किया जाता है। प्रश्न करते समय कतिवारम इस प्रकार इसका प्रयोग होता है। अहम् इदानीम् एकाम् कथाम् वदामि सावधानम् श्रुण्वन्तु। कश्चन महाराजः सः बहु परिश्रमेण राज्यं परिपालयति स्म। प्रजानां हितार्थं बहुधा प्रयत्नं करोति स्म। तथापि सर्वदा महाराजस्य समस्याः। समस्यानां परिहारार्थं महाराजः प्रयत्नं करोति, तथापि नूतनाः नूतनाः समस्याः आगच्छन्ति स्म। महाराजः श्रान्तः। सः स्वगुरोः समीपं गतवान्। गुरुः एकस्मिन् अरण्ये वासं करोति स्म। महाराजः गुरुसमीपं गत्वा स्वकष्टानि निवेदितवान्। गुरुः उक्तवान्, एवं चेत् राज्यं त्यजतु। महाराजः उक्तवान्, कथं राज्यं त्यजामि? राज्ये इतोपि अराजकता अधिका भवति, सर्वं विपर्यस्तं भवति। एवं वा? तर्हि भवतः पुत्राय राज्यं ददातु इति गुरुः उक्तवान्। महाराजः वदति, मम पुत्रः बालकः, सः राज्यपरिपालने असमर्थः इति। एवं चेत् एकं कार्यं करोतु, सम्पूर्णं राज्यं मह्यं ददातु, अहं परिपालयामि इति उक्तवान्। महाराजस्य बहु सन्तोषः, निश्चयेन ददामि, भवते राज्यं ददामि इति उक्तवान्। तर्हि जलमानयतु, राज्यदानं करोतु इति गुरुः उक्तवान्। महाराजः अपि जलमानयति, भवते राज्यं दत्तवान् अस्मि, इदं न मम इत्युक्त्वा महाराजः दानं कृतवान्। गुरुः पृच्छति, भवान् इदानीं कुत्र गच्छति? महाराजः उक्तवान्, अहं राज्यं गच्छामि, धनकोशतः किञ्चित् धनं स्वीकरोमि, अन्यदेशं गत्वा वाणिज्यं करिष्यामि। गुरुः उक्तवान्, धनकोशः मम, राज्यमपि ममैव, भवान् कथं धनं स्वीकर्तुं शक्नोति इति। क्षम्यताम्, अहं किं करोमि? तर्हि एकं कार्यं करोतु, अहं तु सन्यासी, राज्यपालनस्य व्यवस्थां कर्तुम् अहम् अशक्तः, मम एकः उत्तमः साहाय्यकः आवश्यकः, भवान् मम साहाय्यकः भवतु, राज्यं गच्छतु, राज्यपरिपालनं करोतु, अहं वेतनं दास्यामि इति गुरुः उक्तवान्। महाराजः अङ्गीकृतवान्, राज्यं गत्वा राज्यपरिपालनम् आरब्धवान्। मासद्वयम् अतीतम्, गुरुः राज्यं गतवान्, महाराजं दृष्ट्वा कुशलप्रश्नं कृतवान्, कथं चलति, स्वस्थं चलति वा इति पृष्टवान्, कष्टमस्ति वा इति। महाराजः उक्तवान्, मम किमपि कष्टं नास्ति, अहं तु सेवकः, अहोरात्रम् अश्रान्तं परिश्रमं करोमि, किन्तु कष्टं सुखं दुःखं हानिः किमपि मां न बाधते इति उक्तवान् महाराजः। गुरुः हसन् उक्तवान्, सहोदर, अयमेव कर्मयोगः, इदं न मम इति भावेन कार्यं कुर्मः चेत् कष्टशतानि अपि सोढुं सामर्थ्यमागच्छति इति। कथां ज्ञातवन्तः किल? धन्यवादः, नमो नमः। अब ये पाठ समाप्त करेंगे, अगली बार हम फिर मिलेंगे, तब तक के लिए धन्यवाद।